आम्ध्रारण्यबिले तपस्थितवतीं पञ्चाग्निमध्यस्थितां हस्तेनोतव शिरोभरेण हृदयं सृष्ट्वा जडधारिणीं कामाक्षीं भजसाङ्घ्रिनाभिसुषुमाम् एकक्रियपादस्थितां योगध्यानपरायणीं त्रिभुवनक्षेमं करीं भार्गवीं पश्चाद्विभाग परिक्लुप्तजटाकलाभां प्रत्यक्रबल्गलधरां वसितत्रिपुण्ड्रां पञ्चाक्षरीं जपपटीं ददरीं च माला।